क्षीराशिशर्मसाय दिव्यतेजोमूर्तये श्री शांतनाथाय शांतिकराय सर्वविघ्नप्रणाशनाय सर्वरोगात्मकनाशनाय सर्वप्रकृतशत्रुपद्रविनाशनाय सर्वक्षामडामरविनाशनाय ॐ राम ह्रीं रूं रौं रौं श्यां क्षीं छूं छौं च अस्यावसानः चतुर्दशङ्गस्य तदेव च अस्य ग्रामस्य नगरस्य जनपदस्य प्रान्तस्य देशस्य विश्वस्य शान्तिदारा कर्तारः तस्य सर्वशान्तिं तुष्टिं पुष्टिं कुरु कुरु वशत् स्वाहा। ॐ नमो वयोदुर्घटमानस्य यशस्य च कं जलन्तं गच्छै आयासं पायलं भूयालं भूयालं जयवाजाधिवासं जयवाजाधिवासं भूयुर्वा शब्दीशतं दति लग्नं स्वाहा। ॐ राम श्यामं भूयन्तारम् ॐ ह्रीं क्षीं नमो शिवायम् ॐ ह्रूं सुं नमो वायुवायम् ॐ रौं सौं नमो वज्रायम् ॐ रः शरणं भूयो सौं सौं चत्तारि मङ्गलं हरियन्ता मङ्गलं सिद्धा मङ्गलं सारो मङ्गलं किं प्रणतो दम्भोऽहं चत्तारि लोकतमा हरियन्ता लोकतमा सिद्धा लोकतमा सारो लोकतमा किं प्रणतो दम्भोऽहं चत्तारि शरणं पवजां हरियन्ते शरणं पवजां सिद्धे शरणं पवजां सारो शरणं पवजां किं प्रणतं दम्भोऽहं पवजां इति अनादि मूलमन्त्रे नमः शान्तिरारावश इति अनादि मूलमन्त्रे नमः शान्तिरारावश इति अनादि मूलमन्त्रे नमः शान्तिरारावश शिवं सर्वप्रजानां प्रभुवर्वां धार्मिको भूमिपालः काली काली च वृष्टिं वितुर्मुग्वा व्याधु यन्त्रनाशं दुर्भिक्षं चौरमादि क्षमज्योतामाश्वजीवलोके जयनीन्दं ध्रमचक्रं प्रसन्नस्वकृपराय प्रध्वस्तघातकर्माणां केवलज्ञानभास्करं कुर्वन्तु ज्योतां शान्तिश्वतः सम्पूजिकाणां प्रतिपालकाणां यतीन्द्रसामान्य तपोधनाय देशस्य राशस्य पुरस्य राज्ञो करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान्।